येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं तदुक्ति परिभाव्य च वैयाकरणसूत्रान् इदानीं वयम् आरम्भं कुर्मः। स्त्रीप्रत्ययप्रकरणस्य न यासयोः इति सूत्रम् आरब्धम् अस्माभिः। तत्र न यासयोः इति सूत्रम् आरब्धम्। यत्तदोः इत्त यत्तदोः अस्य इत्त न स्यात् इति सूत्रार्थः उक्तः। यच्छब्दस्य तच्छब्दस्य च पूर्वोक्त ककारात् पूर्वस्य अकारस्य इत्थं न भवति इति निषेधः। तत्र प्रत्ययस्थात् पूर्वस्य इदाप्यसुपः इति सूत्रेण ककारात् पूर्वस्य अकारस्य इकारादेशः भवितुमर्हति। तस्य निषेधः क्रियते अनेन सूत्रेण। यत्ततोः इति सूत्रे न या सा योः इति अस्ति, या सा इति अस्ति, परन्तु या सा इति केवलं प्रथमा एकवचनम् इति निर्देशः नास्ति। तद् दर्शयितुमेव वृत्तौ यत् तत् इति उक्तम्। अर्थात् पूर्णशब्दस्य तत्र यच्छब्दस्य तच्छब्दस्य च तत्र विवक्षा अस्ति, न तु केवलं प्रथमा एकवचनं या सा इति। तदग्रे विवरणं करिष्यामि। तत्र सूत्रार्थः प्रतिपादितः मया। यत् तत् एतयोः द्वयोः अकारस्य इत्थं न भवति इति उक्तम्। तत्र अहम् एतदपि ह्यः उक्तवान्। या सा इति यत् तत्र अनुकरणमस्ति, षष्ट्यन्तप्रयोगः। तत्र टाप् निर्देशः नास्ति, केवलं या सा इति निर्देशः नास्ति। तत्र यत्ततोः इति अस्ति, तेन कारणेन तत्र अग्रे उदाहरणे तत्र आचार्येण तत् सूचितमपि अस्ति, तस्यापि नीत्याय। कृपया म्यूट् कुर्वन्तु भवन्तः। अस्तु, तर्हि अस्तु, अग्रे गच्छामः। तर्हि तत्र एतस्य सूत्रस्य उदाहरणद्वयं तत्र अस्ति। यका सका इति उदाहरणद्वयं। या सा तस्मिन्नेव अर्थे यका सका इति रूपमस्ति। या सा इत्यर्थे एव तत्र अकच् प्रत्ययान्तः शब्दः तत्र यका सका इति भवति। तत्र एवमस्ति, यच्छब्दात् मूलशब्दः
तत्र यत् इति मूलशब्दः यत् इति मूलशब्दः यत् इति अस्ति। ततः अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति नियमः। तदनुसारं तत्र यत् इत्यस्मात् अकच् भवति, तेः प्राक् भवति। तेः प्राक् भवति इति टी इत्युक्ते अत्र अत्। तर्हि टी पूर्वं भवति, तर्हि तत्र किं भवति? तत्र या क त इति भवति, राइट? यकत् इति भवति। अकच् अव्यय सर्वनाम्नाम् अकच् प्राक्तेः इतः पूर्वमपि अस्माभिः एतत् सर्वका इत्यत्र उक्तमस्ति। तत्र यकत् इति भवति। अहमेवं करिष्यामि, उभयमपि अहं पश्यामि, एकत्रैव उक्त्वा गच्छामः। एवं भवति। यकत् तकत् इति भवति, राइट? कारण समानम् अस्ति इति कृत्वा एकत्र करणं सरलमस्ति। यकत् तकत् इति तत्र प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः भवति। सुप्रत्ययः भूत्वा यदादीनामः इति भवन्तः सर्वनामप्रकरणं तत्र पश्यतु। अजन्तपुल्लिङ्गप्रकरणे, अजन्तस्त्रीलिङ्गप्रकरणे सर्वमस्ति। त्यदाद्यत्वं, त्यदादीनामः इति त्यदाद्यत्वं भवति। तर्हि त्यदाद्यत्वं भवति चेत् तत्र किं भवति इत्युक्ते यक आ इति भवति। तत्र तक आ इति भवति, राइट? त्यदादीनामः इति भवति। पुनः पररूप एक पूर्व तत्र किं भवति? पररूप एकादेशः भवति। यक अनन्तरं तक इति रूपद्वयं भवति। तत्र एवं भिन्नं भिन्नम् अस्ति। एतद् भवन्तः अहं समानं कृत्वा गच्छन् अस्मि। यक तक। तर्हि ततः पुनः किं भवति? टाप् प्रत्ययः भवति। टाप् प्रत्ययः भवति चेत् यक आ इति भवति एकत्र, अपरत्र तक आ इति भवति। पुनः तत्र सवर्णदीर्घे यका इति रूपं भवति, तका इति रूपम् इति प्रातिपदिकं भवति। इति अस्माकं प्रातिपदिकसिद्धिः। पश्यतु, यका तका, एतदेव तत्र रूपं दत्तमस्ति। यका तका इति एवं प्रक्रिया अस्ति। यका तका। एतस्मिन् विषये अधिकविवरणं यदि आवश्यकं चेत् अजन्तपुल्लिङ्ग तत्र अलन्तपुल्लिङ्गप्रकरणे एतस्मिन् विषये तत्र दत्तमस्ति। तत्र भवन्तः द्रष्टुं शक्नुवन्ति। विशेषतया किमपि नास्ति, अहं सर्वम् उक्तवान् अस्मि। अत्र यका तका इति अस्ति। तर्हि अत्र यका तका इत्यत्र किं भवितुमर्हति? अत्र पश्यतु, प्रत्ययस्थात् कात् पूर्वात् प्रत्यये ककारः, कात् पूर्वस्य इदाप्यसुपः इति सूत्रेण अत्र ककारपूर्ववर्ती अकारस्य किं भवितुमर्हति? तत्र इकारादेशः भवितुमर्हति। इकारादेशः भवितुमर्हति। तस्य निषेधः क्रियते अनेन सूत्रेण, न यासयोः इति। अर्थात् यत्ततोः यकारः यत् तत् एतयोः अकारस्य इकारादेशः न भवति। तर्हि अत्र यकारोत्तर अकारः, तकारोत्तर अकारः अथवा ककारात् पूर्वस्य अकारस्य किं न भवति? तत्र इकारादेशः न भवति। तस्मात् सुप्रत्ययः भवति। सुप्रत्यये तत्र एवमेवं लोपे यका तका इति रूपं भवति।
तत्र तदनन्तरम् आचार्यः यकाम् इति द्वितीया, तकाम् इति द्वितीया दत्तमस्ति इति रूपं दत्तमस्ति। तद् किमर्थम् इत्युक्ते तद् रूपनिर्देशः यका तका इति उक्त्वा कार्यं समाप्तं भवति स्म, परन्तु आचार्यस्य आशयः सः तत्पूर्वं मया उक्तम्, अत्र सूत्रे या सा इति विवक्षा नास्ति। या सा इति विवक्षा भवति चेत् अयं नियमः केवलं प्रथमा एकवचनस्य कृते एव भवति। यत्ततोः इति शब्दस्य ग्रहणं करोति चेत् तस्य सर्वरूपेषु अयं नियमः भवति इति आशयः। अस्य सर्वरूपेषु अयं नियमः भवति। तेन कारणेन तद् दर्शयितुमेव यकां तकाम् इति द्वितीया एकवचनं तत्र दर्शितम्। अन्यथा तत्र इकां तिकाम् इति भवति स्म। यदा केवलं प्रथमा एकवचने एव भवति, अन्येषु रूपेषु न भवति इति यदि विवक्षा अस्ति, तर्हि प्रथमा द्विवचनाद् आरभ्य अन्यत्र सर्वत्र किं भवति स्म? तत्र ककारात् पूर्वस्य अकारस्य इकारादेशः भवति स्म। आचार्यस्य विवक्षा केवलं प्रथमा एकवचनम् इति नास्ति। तस्य यत् तत् इति शब्दस्य ग्रहणं तत्र अस्ति, विवक्षा अस्ति। तद् दर्शयितुम् अत्र द्वितीया एकवचनमपि दत्तमस्ति, यकां तकाम् इति तत्र द्वितीया एकवचनं दत्तमस्ति। तावदेव एतस्मिन् विषये विवरणं करणीयम् इति मन्ये। आम्, अग्रे गच्छामि। न यासयोः इति यका सका, यकां सकाम् इति मया विवरणं दत्तम्। अस्मिन् सूत्रे अनेकानि वार्तिकानि सन्ति अस्मिन् सूत्रे। तदा अद्यतनदिवसः पूर्णं वार्तिकदिवसः स्यात्। तत्र प्रथमं वार्तिकं त्यकनश्च निषेधः इति प्रथमं वार्तिकम्। तत्र त्यकनश्च निषेधः इति वार्तिकम्। त्यकनश्च निषेधः इति अस्ति। एवमस्ति, त्यकनः च त्यकन् इति प्रत्ययः अस्ति। त्यकन् इति प्रत्ययः भवति। तस्य त्यकन् इति प्रत्ययस्यापि तत्र सूत्रमस्ति, उपाधिभ्यां त्यकन् आसन्न आरूढयोः इति सूत्रम्। उपाधिभ्यां तत्र किं भवति? त्यकन् आसन्न आरूढयोः इति एकं सूत्रमस्ति। एतदस्ति सूत्रम्। उपाधिभ्यां त्यकन् आसन् आरूढयोः इति एकं सूत्रं पञ्चमाध्याये। तत्र किमस्ति? उप अधि पूर्वाभ्यां तत्र किं भवति? आसन्न आरूढयोः। आसन्न अस्मिन् अर्थे, आरूढ अस्मिन् अर्थे अधि उपसर्गाद् संज्ञायाः विषये स्वार्थे त्यकन् इति प्रत्ययः भवति इति त्यकन् प्रत्ययः अत्र अस्ति। त्यकन् प्रत्ययः विधीयते। तद् त्यकन् प्रत्ययस्य नास्ति इति अस्ति तत्र। त्यकन् प्रत्ययात् पूर्वस्य ककारस्य, त्यकन् प्रत्यये यः ककारः भवति, त्यकन् प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इत्वं नास्ति इति वार्तिकस्य अर्थः। त्यकन् इति अस्ति। त्यकनः च इत्वस्य निषेधः वक्तव्यः इति तत्र वार्तिकस्य अर्थः। त्यकनः च इत्वस्य निषेधः वक्तव्यः इति वार्तिकस्य अर्थः। तत्र वयं पश्यामः, कदाचित् अत्र दत्तं स्यात्, अत्र दत्तमस्ति सर्वं, भवन्तः द्रष्टुं शक्नुवन्ति। तत्र पश्यतु, त्यकन् प्रत्ययान्तस्यापि प्रत्ययस्थादिति इत्वप्रतिषेधो वक्तव्यः इत्यर्थः इति वार्तिकस्य अर्थः। वार्तिकस्य अर्थः मनोरमायां दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। त्यकन् प्रत्ययान्तस्यापि
प्रत्ययस्थादिति इत्वप्रतिषेधः वक्तव्यः। तत्रापि ककारात् पूर्वस्य अकारस्य प्रत्ययस्थादिति सूत्रेण इकारादेशः भवितुम् अर्हति, तस्य प्रतिषेधः वक्तव्यः इति। तर्हि तेन तत्र उदाहरणद्वयं तत्र दत्तमस्ति। उपत्यका अथित्यका इति उदाहरणद्वयं दत्तमस्ति। तत्र उपत्यका इत्युक्ते पर्वतस्य समीपवर्ती प्रदेशः, एतस्मिन् अर्थे उपत्यका इति प्रयोगः भवति। अनन्तरं तत्र तत्र किमस्ति, पर्वतस्य उपरितनप्रदेशः, तस्मिन् अर्थे तत्र किं भवति, अथित्यका इति प्रयोगः इति तत्र रूपद्वयं। तत्र उपत्यका अद्रेः आसन्ना भूमिरूर्ध्वम् अथित्यका इति तत्र अमरकोशः अस्ति। उपत्यका अद्रेः आसन्ना, पर्वतस्य समीपप्रदेशः भूमिः, भूमिः ऊर्ध्वम् अथित्यका इति। उपत्यका इत्युक्ते अद्रेः आसन्ना, अद्रेः पर्वतस्य समीपप्रदेशः इत्यर्थः। भूमिः ऊर्ध्वम् अथित्यका, पर्वतस्य अद्रेः ऊर्ध्वं भूमिः अथित्यका इति, अर्थात् उपरितनप्रदेशस्य अथित्यका इति तत्र अस्ति। तर्हि तत्र एवं तत्र शब्दयोः अर्थः उपत्यका अथित्यका इति। तत्र एवमस्ति, तत्र पश्यामः वयं, तदपि दत्तमस्ति उपाधिभ्याम् उप अधि त्यगन् आसन्न आरूढयोः इति त्यगन् प्रत्ययः। उप इत्यस्मात् अनन्तरम् अधि इत्यस्मात्, तत्र एवं वयं पश्यामः। तत्रापि समानशब्दाः भवन्ति। तत्र किमस्ति, प्रथम उप, उप इत्यस्मात् कः प्रत्ययः, त्यगन् इति प्रत्ययः। अधि इत्यस्मात् त्यगन् इति प्रत्ययः। एवं द्वयं समानमेव गच्छामः। तर्हि किं भवति, किं भवति तत्र, एवं एवं त्यगन् आरूढयोः इति सूत्रेण। तर्हि तत्र नकारस्य लोपः। तर्हि किं भवति, किं रूपं, किं प्रातिपदिकं भवति, उपत्यका इति एकं प्रातिपदिकं भवति। अनन्तरं टाप्, तत्रापि अथित्यका इति भवति, तस्मात् टाप्, आ इत्युक्ते टाप् इति गणनीयम्। तत्र रूपं भवति, प्रातिपदिकं भवति उपत्यका इति सवर्णदीर्घः, अपरप्रातिपदिकः भवति किं भवति, अथित्यका इति भवति, राइट। उपत्यका अथित्यका इति प्रातिपदिकद्वयम् इदानीम् अस्माकम् अस्ति। अत्र पश्यन्तु भवन्तः, अत्रापि एवं सर्वे नियमाः अनुकूलाः सन्ति। ककारात् पूर्वस्य अकारस्य इकारादेशार्थं प्रत्ययस्थ ककारः अस्ति, अग्रे टाप् अस्ति, सः टाप् असुपः अस्ति, अन्य सर्वनियमाः सन्ति। तेन कारणेन अत्र किं भवितुमर्हति, प्रत्ययस्थात् कात् पूर्वस्य इदाप्यसुपः इति सूत्रेण तत्र ककारात् पूर्वस्य अकारस्य इकारादेशः भवितुमर्हति। तर्हि अनेन वार्तिकेन अत्र त्यगन् प्रत्ययः अस्ति इति कारणेन तत्र किं भवति, तस्य ककारात् पूर्वस्य अकारस्य इकारनिषेधः क्रियते, इकारस्य निषेधः क्रियते। इकारनिषेधः क्रियते इति कृत्वा तत्र उपत्यका इत्येव भवति, अनन्तरम् अथित्यका इत्येव भवति, तत्र इकारः न भवति इति तस्य आशयः। तस्मात् पुनः प्रथम एकवचने तत्र सुप्रत्यये किं भवति, तत्र हल्यादिलोपे एवमेव रूपं भवति, उपत्यका इति भवति, अथित्यका इति भवति। एवं रूपं भवति। एवं रूपं भवति इति तस्य उदाहरणानि। तावदेव तत्र तस्मिन् विषये वक्तव्यमस्ति। त्यगनश्च निषेधः इति तत्र वार्तिकं
वार्तिकस्य विवरणम् अत्र सम्पूर्णम्। तत्र वयं पश्यामः उपत्यका अनन्तरम् अथित्यका इति अस्ति। अग्रिमं वार्तिकमस्ति आशिषि गुणश्च न इति अग्रिमं वार्तिकम्। आशिषि गुणश्च न इति अस्ति। तत्र आशिषि गुणः च न, आशिषि गुणः च इत्थं न। तत्र किमस्ति? वुन् प्रत्ययः भवति। वुन् प्रत्ययः भवति चेत् आशिषर्थे तत्र आशिषि च इति तत्र वुन् प्रत्ययः भवति। आशिषि च इति तत्र जीवधातु अनन्तरं भूधातु उदाहरणद्वयं तत्र दत्तमस्ति। तत्र किं भवति? आशीर्वादार्थे, अर्थात् वयं जानीमः न कस्मिन् अर्थे तातङ् आशिष्य अन्यतरस्यां, तत्र तु इत्यस्य स्थाने तातङ् आदेशः भवति खलु, यदा भवतु भवतात् भवतां भवतु किमिति किमुक्तवती? तुष्योस्तातङ् आशिष्यन्यतरस्यां। तुष्योस्तातङ् आशिष्यन्यतरस्याम् इति तत्र तातङ् आदेशः भवति आशिषि, तस्य विषये वदति। अर्थात् तदेव आशिषि इत्युक्ते तस्य आशयः आशीर्वादार्थे इत्यर्थः। आशीर्वादार्थे तत्र भवतात् इति अर्थे, भवतात् इत्यर्थे किं भवति? तस्मिन् अर्थे धातोः आशिषि च इति एकं सूत्रमस्ति। आशिषि च इति सूत्रेण तत्र वुन् भवति। वुन् भवति, तत्र दर्शयामि अहम्। आशिषि च इति सूत्रमस्ति। एतत् सूत्रमस्ति आशिषि च इति सूत्रेण तत्र किं भवति? वुन् आदेशविधायकं सूत्रम्। आशिषि गम्यमाने धातुमात्राद्, आशिषि गम्यमानायां धातुमात्राद् वुन् प्रत्ययः भवति इति। पश्यतु, जीवतात् इत्यर्थे जीवकः, अर्थात् चिरं जीवतु इत्यर्थे जीवतात् इति शब्दः आशीर्वादः। तस्मिन् अर्थे कः प्रयोगः? जीवकः। नन्दतात् इति किं भवति? नन्दकः। भवतात् इत्यर्थे भवकः इत्यादि प्रयोगाः भवन्ति। अयं विशेषप्रयोगः। तत्र एतद् तृतीय अध्यायस्य प्रथमपादस्य सूत्रमस्ति आशिषि च इति सूत्रमस्ति। वुन् प्रत्ययान्तः शब्दः एषः। वुन् भवति चेत् वयं जानीमः, वुन् भवति चेत् युवोरनाकौ इति अक आदेशः भवति। युवोरनाकौ इति अक आदेशः भवति। तर्हि अत्र पश्यामः वयं। तर्हि अत्र विषयः एवमस्ति, आशिषि अर्थे गम्यमाने, आशीरर्थे गम्यमाने आशीर्वादार्थे कृत वुन् प्रत्ययस्य ककारात् पूर्वस्य अकारस्य इत्थं न भवति इति वार्तिकार्थं पश्यामः बालमनोरमायाम्। आशिषि यः वुन् तस्य यो अयम् आदेशः, यो अयम् अक आदेशः तदकारस्य प्रत्ययस्थात् पूर्वस्य इति इत्थं न इति वक्तव्यम् इति वार्तिकस्य विस्तरेण अर्थः मनोरमायां दत्तमस्ति। भवन्तः तद् नोट् कर्तुं शक्नुवन्ति। आशिषि यः वुन् तस्य यः अयम् अक आदेशः, अर्थात् युवोरनाकौ इति अक आदेशः तद् अकारस्य, अर्थात् अक इत्यत्र ककारात् पूर्वस्य अकारस्य प्रत्ययस्थात् इति इत्थं न, प्रत्ययस्थात् पूर्वस्य इताप्यसुपः इति सूत्रेण तत्र किं न भवति? तत्र इकारादेशः न भवति, न वक्तव्यम् इति तस्य आशयः इति तत्र वार्तिकस्य अर्थः। इत्थनिषेधात्मक इत्थनिषेधवार्तिकम्। अत्र प्रथम शब्दः अस्ति, कः अस्ति? प्रथमः शब्दः जीवका इति शब्दः।
जीव धातु अस्ति। जीव धातोः आशिषि वुन् इति वुन् प्रत्ययः भवति। अपरम् उदाहरणमस्ति भू धातु अस्ति, तस्मादपि वुन् प्रत्ययः भवति। आम् मिलित्वा गच्छामः। वुन् प्रत्ययः भवति। जीव धातोः वुन् प्रत्ययः भवति तर्हि तत्र किं भवति? जीव अक इति भवति। अत्र किं भवति? अत्र भू इति भवति, अक इति भवति। भू अक इति भवति चेत् तत्र किं भवति? भू अक इति भवति चेत् तत्र तत्र भू इत्यस्य गुणः भवति सार्वधातुकगुणः। तर्हि भो अक इति भवति। तदनन्तरम् अवादेशे भाव अक इति भवति। गुणः एतद्वयम्। ओ एकत्र गच्छति चेत् एषा समस्या अस्ति। अस्तु, एकैकं पश्यामः। तत्र किम् अस्तु, भव अक इति भवति। तर्हि मिलित्वा किं भवति इदानीं? जीवक इति भवति, अपरं तु भवक इति भवति। राइट? जीवक भवक, भूधातोः विषयः उक्तः मया। भो अनन्तरं भव। ठीक है। अग्रे जीवक भवक इत्यत्र पश्यतु भवन्तः। अत्र पुनः किं भवति? टाप् भवति, अजाद्यतश् टाप्, टाप् भवति। तर्हि किं रूपं भवति? किं प्रातिपदिकं भवति? जीवका इति प्रातिपदिकं भवति, अनन्तरं भवका इति प्रातिपदिकं भवति। अत्र एतत् भवितुम् अर्हति। अत्र ककारः अस्ति, तस्मात् ककारात् पूर्वस्य अकारस्य प्रत्ययस्तात् कात् पूर्वस्य इदाप्यसुपः इति सूत्रेण तत्र किं भवितुम् अर्हति? तत्र इकारादेशः भवितुम् अर्हति। तस्य इकारादेशस्य निषेधः क्रियते अनेन वार्तिकेन आशिषि गुणश्च न इति वार्तिकेन। तत्र आशिषि गुणश्च न इति वार्तिकेन अत्र अकारात् पूर्वस्य ककारात् पूर्वस्य अकारस्य इकारादेशः निषिध्यते। तर्हि तत्र एवं रूपं भवति। जीवका इति भवति, भवका इति भवति। अन्यथा जीविका भविका इति भवति स्म। अन्यथा जीविका भविका इति भवति स्म। तथा एवं रूपं भवति। तर्हि एवं तद् तावदेव वक्तव्यमस्ति। जीवका आशिषि गुणश्च न इति अभवत् चर्चिता। जीवका भवका इति। अग्रिमं वार्तिकमस्ति उत्तरपदलोपे न। उत्तरपदलोपे न इति वार्तिकम्। उत्तरपदलोपे न। उत्तरपदलोपे इत्वं न। उत्तरपदस्य लोपः यत्र भवति तत्र इत्वं न। यदा देवदत्तिका अनन्तरं देवका इति तत्र एक उत्तरपद लुप्तरूपमस्ति, एक उत्तरपद सहितरूपमस्ति इति रूपद्वयम्। तत्र उत्तरपदेति उत्तरपदलोपे अपि इत्वं न इति वक्तव्यम् इत्यर्थः। पश्य, तत्र एवमस्ति सूत्रार्थः, वार्तिकस्य अर्थः दत्तः। उत्तरपदलोपे अपि इत्वं न। एतत् सर्वम् इत्वं समानम्। इदानीं प्रति वार्तिकं मया वक्तव्यं नास्ति। प्रत्ययस्तात् पूर्वस्य इति सूत्रं भवन्तः स्मरन्तु। तर्हि तत्र देवक इति शब्दः, देवका इति शब्दः भवति। तत्र एवमस्ति, देवदत्तिका अनन्तरं देवका समानार्थः, समानार्थः भवति। तत्र एवमस्ति, देवदत्तशब्दः,
देवदत्त शब्दात् तत्र किं भवति? देवदत्त शब्दात् देवदत्त शब्दात् तत्र किं तत्र देव तां दर्शयामि। देवदत्त इति शब्दः, देवदत्त इति शब्दः, देवदत्त शब्दात् किं भवति? कप्रत्ययः भवति स्वार्थे, स्वार्थे कप्रत्ययः भवति। तत्र अनुकम्पायाम् अनुकम्पायाम् इति एकं सूत्रमस्ति। अनुकम्पिता देवदत्ता इति स्त्रीलिङ्गशब्दः। अनुकम्पिता देवदत्ता इत्यर्थे तत्र देवदत्ता इति शब्दः अस्ति, स्त्रीलिङ्गशब्दः। इत्यर्थे अनुकम्पिता देवदत्ता इत्यर्थे तत्र देवदत्ता इति शब्दात् तत्र कप्रत्ययः भवति, स्वार्थे कप्रत्ययः भवति। तर्हि किं भवति? तत्र देवदत्ता शब्दात् कप्रत्ययः भवति। तत्र तत्र विकल्पेन तर्हि देवदत्त शब्दात् देवदत्त कप्रत्ययः भवति, राइट? ने देवदत्ता इति शब्दात् न, देवदत्त शब्दादेव कप्रत्ययः भवति, तदनन्तरं टाप् भवति, तर्हि देवदत्तका इति भवति, राइट? तर्हि एकक्षणं दर्शयामि। देवदत्तका इति अस्ति। देवदत्तका इत्यत्र पश्यतु, देवदत्तका इत्यत्र कथं भवति? भवन्तः पश्यन्तु, तत्र प्रत्ययस्तात् कात् पूर्वस्य इदाप्यसुपः इति सूत्रेण तत्र किं भवति? ककारात् पूर्वस्य अकारस्य इकारादेशः भवति। इकारादेशः भवति चेत् देवदत्तिका इति तत्र रूपं भवति, देवदत्तिका इति भवति। इति एकः विषयः। एतत्तु उत्तरपदलोपः न, सामान्यविषयः। इदानीम् उत्तरलोपः भवति, उत्तरपदस्य लोपः भवति चेत् कथं भवति इति वयं पश्यामः। तत्र किमस्ति? अत्र तत्र एवमस्ति, ठाजादौ ऊर्ध्वं द्वितीयादचः अनजादौ च विभाषां लोपो वक्तव्यः इति वार्तिकम्। कुत्र? ठाजादावूर्ध्वं द्वितीयादचः, कदाचित् अत्र स्यात्। पश्यतु, अत्र दत्तमस्ति देवदत्तशब्दः, देवदत्तशब्दात् स्वार्थे कः? ठाजादौ ऊर्ध्वं द्वितीयादचः अनजादौ च विभाषा लोपो वक्तव्यः इति तत्र दत्तशब्दस्य लोपः भवति। एतेन वार्तिकेन अनजादौ च विभाषा लोपो वक्तव्यः। भवन्तः द्रष्टुं शक्नुवन्ति। अनन्तरं प्रत्येकम् इदानीं कर्तुं न शक्नोमि अहं, कारणं बहूनि सूत्राणि अत्र मध्ये मध्ये भवन्ति। यदि यद् अनिवार्यमस्ति तद् दर्शयामि, अन्यत् अहं त्यजामि, भवन्तः द्रष्टुं शक्नुवन्ति अनन्तरं। तत्र एवम् एतद् वार्तिकं तत्र स्मरतु। किम्? अनजादौ च विभाषा लोपो वक्तव्यः इति तत्र दत्तशब्दस्य लोपः भवति। दत्तशब्दस्य लोपः भवति चेत् अत्र देवदत्तका इति अस्ति। देवदत्तका इत्यस्मात् दत्तशब्दस्य लोपः भवति। तर्हि किं भवति? देवका इति भवति उत्तरपदं। देवदत्त इति दत्त इति उत्तरपदस्य अत्र लोपः भवति अनेन वार्तिकेन। तर्हि देवका इति भवति, तत्र उत्तरपदलोपः जातः। तर्हि देवका इत्यत्रापि प्रत्ययस्तात् कात् पूर्वस्य इति सूत्रेण ककारात् पूर्वस्य अकारस्य इकारादेशः भवितुमर्हति। तत्रापि एवं सर्वमस्ति, सर्वनिमित्तानि तत्र सन्ति एव। तर्हि तस्य निषेधः क्रियते अनेन वार्तिकेन। किमस्ति? उत्तरपदलोपे न। अत्र दत्त इति उत्तरपदस्य लोपः जातः, तस्मात् रूपात् पुनः तत्र किं न भवति?
ककारपूर्ववर्ती आकारस्य तत्र किं न भवति, इकारादेशः न भवति। तस्माद् सुप्रत्यये तत्र देवका, तस्य लोपे देवका इति रूपं भवति। तत्र उत्तरपदलोप अभावे, उत्तरपदस्य लोपः यत्र नास्ति, उत्तरपदस्य लोपः नास्ति चेत् तत्र तु किं भवति, उत्तरपदस्य लोपः नास्ति चेत् तत्र तु देवदत्तिका इत्येव रूपं भवति। तदपि उदाहरणद्वयमपि तत्र दर्शितमस्ति। तत्र एतद् किमर्थमिति तद् दर्शयितुमेव तत्र दत्तमस्ति। अर्थात् उत्तरपदलोपे इत्त्वं नास्ति, उत्तरपदलोपाभावे इत्त्वम् अस्ति। उत्तरपदलोपः नास्ति चेत् देवदत्तिका इति रूपं भवति। उत्तरपदलोपः भवति चेत् तत्र किं भवति, देवका इति रूपं भवति। इति रूपद्वयं तत्र एतस्मिन् विषये अस्ति। तावदेव अस्ति। तत्र एतावत् उक्त्वा वयं पुनः अग्रे गच्छामः। तत्र अग्रिमं वार्तिकं क्षिपकादीनां च न इति एकं वार्तिकं। क्षिपकादीनां च न इति वार्तिकं। क्षिपकादीनां च न इत्युक्ते क्षिपकादीनां च इत्त्वं न। क्षिपका, ध्रुवका, कन्यका, चटका इत्यादि शब्दाः तत्र सन्ति एतस्मिन् गणे। क्षिपकादीनां च न जानामि, एकवारं वयं पश्यामः अत्र द्रष्टुं शक्नुमः वा इति। तावान् समयः अपि नास्ति अस्माकम्। अस्ति, तदेव गणः अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। भवतां स्क्रीन् मध्ये अस्ति इदानीं। तत्र क्षिपकादिगणः तत्र दृश्यते। अन्तिमं क्षिपकादिगणः क्षिपका, ध्रुवका, चरका, सेवका, करका, चटका, अवका, लहका, अलका, कन्यका, ध्रुवका, ईडका इति एते सर्वे शब्दाः तत्र अस्मिन् गणे भवन्ति। क्षिपकादिगणपठितशब्दाः एते। क्षिपकादिगणपठितशब्दाः एते। एतेभ्यः शब्देभ्यः इति विषयः। क्षिपकादीनाम् एतेषां शब्दानां ककारपूर्ववर्ती आकारस्य इत्त्वं न भवति इति तस्य आशयः। एतेषां शब्दानां क्षिपकादीनां किं न भवति, क्षिपकादीनां च इत्त्वं न। अर्थात् स एव पूर्वतननियमः। तत्र पश्यामः, क्षिपकादि शब्दानाम् इत्त्वं न इति वक्तव्यम् इति। क्षिपकादिगणं तत्र अस्ति, तत्र भिन्नभिन्नधातवः सन्ति। तद् उदाहरणसन्दर्भे वदामि। तत्र पश्यतु, वार्तिकस्य अर्थं पश्यतु। क्षिपकादि शब्दानाम् इत्त्वं न इति वक्तव्यम् इत्यर्थः। इति तत्र एकैकं पश्यामः वयम्। उदाहरणं पश्यामः। तत्र प्रथमम् उदाहरणमस्ति क्षिपका इति अस्ति। क्षिपधातु, क्षिपधातु कस्मिन् अर्थे अस्ति, क्षिपप्रेरणे इति धातु। क्षिपप्रेरणे इति धातोः तत्र इकुपधात् ज्ञाप्रीकिरः कः कृतन्ते वयं पठितवन्तः। इकुपधात् ज्ञाप्रीकिरः कः इति तत्र कप्रत्ययः भवति। कप्रत्ययः भवति इति कृत्वा तत्र किं भवति, क्षिप शब्दात् तत्र क्षिपधातु कप्रत्ययः क्षिपप्रेरणे। दर्शयामि प्रक्रियां।
क्षिपधातु क्षिपधातोः तत्र किम् उक्तं क्षिपधातु क्षिपतीति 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 या फेङ्कने वाली क्षिपतीति या इत्यर्थे तत्र क्षिपप्रेरणे इति धातोः इगुपधाज्ञाप्रीकिरः कः इति सूत्रेण तत्र किं भवति कप्रत्ययः भवति कप्रत्ययस्य ककारस्य लोपे किं भवति अ भवति मूलतः कः प्रत्ययः अस्ति कप्रत्ययः अस्ति कप्रत्ययः अस्ति तस्य अकारः भवति तर्हि तत्र किं भवति क्षिप इति भवति राइट क्षिप इति भवति चेत् तत्र किं भवति तत्र टाप् प्रत्ययः भवति चेत् तत्र टाप् प्रत्ययः भवति चेत् क्षिपा इति भवति क्षिपा इति भवति क्षिपा इति भवति चेत् तस्मात् पुनः स्वार्थे कप् प्रत्ययः भवति राइट स्वार्थे कप् प्रत्ययः भवति चेत् तत्र केणः इति सूत्रेण तत्र किं भवति ह्रस्वः भवति आकारस्य तत्र क्षिप क इति भवति तस्मात् पुनः टाप् प्रत्ययः तर्हि किं रूपं भवति किं प्रातिपदिकम् अस्माकमस्य अस्ति क्षिपका इति प्रातिपदिकम् अस्ति राइट क्षिपका इति प्रातिपदिकात् पश्यतु अत्र क्षिपादिगण पठितम् अस्ति अत्र प्रत्ययस्तात् पूर्वस्य इति सूत्रेण ककारात् पूर्वस्य अकारस्य इकारादेशः तत्र भवितुम् अर्हति परन्तु अनेन क्षिपकादीनां च इति वार्तिकेन तस्य इकारस्य निषेधः क्रियते तस्य इकारस्य निषेधे सति तत्र पुनः प्रथम एकवचने सुप्रत्ययस्य लोपे क्षिपका इति रूपं भवति द्वितीयम् उदाहरणं तत्र दत्तमस्ति ध्रुवका इति उदाहरणं दत्तमस्ति ध्रुवका इति अस्ति ध्रुवका इत्यत्र कः धातुः ध्रुवस्थैर्ये ध्रुवस्थैर्ये इति धातु तत्र ध्रु इति अस्ति पश्यतु ध्रुस्थैर्ये इति अस्ति अथवा ध्रुवस्थैर्ये इति धातुद्वयमस्ति ध्रुवस्थैर्ये इति धातोः अपि ध्रुवका इति रूपनिष्पत्तिः भवति ध्रुस्थैर्ये इति धातोः तत्र पचाद्यच् तत्र पचाद्यच् भवति गाङ्कुटादिभ्यः इति ङित्वात् न गुणः उवङ् आदेशः भवति ध्रुवशब्दः भवति केवल ध्रुवधातु अपि अस्ति अन्यथा ध्रुस्थैर्ये इति धातोः अपि तत्र ध्रुव इति निष्पत्तिः भवति ध्रुस्थैर्ये इत्यस्य कथं भवति ध्रु इति धातु तस्मात् ध्रुधातोः तत्र उवङ् आदेशः भवति तर्हि उवङ् आदेशः भवति चेत् ध्रुव इति शब्दः भवति तर्हि अस्माकं प्रक्रिया ध्रुव इत्यस्मात् वयं कुर्मः अर्थात् ध्रुवस्थैर्ये इति अस्ति किमस्ति ध्रुस्थैर्ये इत्यपि भवितुम् अर्हति ध्रुवस्थैर्ये इत्यपि भवितुम् अर्हति ध्रुव इति भवति ध्रुव इति धातु स्थैर्ये ध्रुव इति धातु स्थैर्ये स्थैर्यार्थे ध्रुवधातोः तत्र किं भवति ध्रुवधातोः टाप् प्रत्ययः तत्र किं भवति प्रथमं तु तत्र कप्रत्ययः उपबधज्ञाप्रीकिरः तर्हि किं भवति ध्रुव इति भवति तस्मात् टाप् तत्र पुनः सवर्णदीर्घे ध्रुवा इति भवति पुनः तत्र स्वार्थे केणः इति सूत्रेण तत्र किं भवति
ह्रस्वः ध्रुवक इति भवति रैट् पुनः टाप् सवर्णदीर्घः यथा पूर्वं प्रक्रिया ध्रुवका इति भवति ध्रुवका इति अस्ति ध्रुवका इत्यस्मादपि एवमेवं प्रक्रिया भवति तत्र स्पष्टं तत्र एवमस्ति इगोवधा ज्ञापिग्रह इति तत्र एवम् अचिष्णुधातुभ्रुवम् एतत् ध्रुव करोति चेदपि एवमेवं भवति ध्रुवका अत्रापि अनेन वार्तिकेण ककारात् पूर्वस्य अकारस्य इत्त्वनिषेधः क्रियते तेन ध्रुवका इत्येव रूपं भवति इतोपि रूपद्वयमस्ति अहं केवलं तस्मिन् विषये वदामि इदानीं प्रक्रियाकरणस्य आवश्यकता नास्ति अर्थात् भवन्तः अवगन्तुं शक्नुवन्ति इदानीं केवलं धातुं पश्यामः वयं कः धातुः अस्ति अग्रिमशब्दः कः अस्ति कन्यका इति शब्दः कन्यका इति शब्दः तत्र एवमस्ति तत्र एवम् अस्ति कन्यका इति कनी दीप्ति कांति गदिषु इति धातु किमस्ति धातुपाठे कः धातुः अस्ति कनी इति धातुः अस्ति पश्यतु कनी दीप्ति कांति गतिषु इति धातुः अस्ति तस्मात् धातोः निष्पन्नः शब्दः अस्ति कन्यका इति अस्ति कन्यका ग्लो करोति शैन् करोति तेन कारणेन यदा तस्मादेव कन्यका इति टु ग्लो टु शैन् इत्यादि अर्थे तत्र कनी दीप्ति कांति गतिषु इत्यर्थे तत्र अयं शब्दः निष्पन्नः अस्ति कनति इति तत्र क्रियापदमस्ति कनति कनतः कनन्ति कनसि कनथः कनथ कनामि कनावः कनामः इति तर्हि तत्र कन्यका कनति इति प्रयोगः भवति अस्तु नाम तत्र तर्हि कन कनि इति धातु कन इति तिष्यते तत्र कन इति भवति कनि इति भवति चेदपि प्रयोगे तु कन भवति कन इति भवति तस्मात् यक् प्रत्ययः भवति यक् प्रत्ययः भवति कन इत्यस्मात् यक् प्रत्ययः भवति तत्र अध्यादयश्च इति एकं सूत्रमस्ति उणादिसूत्रमस्ति अध्यादयश्च इति कदाचित् अत्र दत्तं स्यात् पश्यतु अत्र दत्तं नास्ति परन्तु किं सूत्रमस्ति अध्यादयश्च इति उणादिसूत्रम् उणादिप्रकरणं यदा वयं पठामः तदा वयं तस्मिन् विषये अधिकं पश्यामः तर्हि तत्र यक् तस्य लोपः तर्हि किं भवति कन्या इति भवति कन्या इति भवति कन्या इति यक् प्रत्ययः भवति तस्मात् टाप् प्रत्ययः भवति चेत् किं भवति कन्या इति शब्दः भवति कन्या इति शब्दः भवति तत्र पुनः तत्र स्वार्थे का अन्य सर्वं यथा पूर्वं कन्यका इति तत्र एवम् अत्रापि अनेन वार्तिकेन निषेधः इकार अकारात् पूर्वस्य इकारस्य निषेधः कन्यका इति भवति अग्रिमम् उदाहरणमस्ति चटका चटका इति उदाहरणमस्ति तत्र किमस्ति चटका चटका इति चट पश्यतु चटभेदने इति धातुः अस्ति चाटयति चाटयतः चाटयन्ति इति प्रयोगः
अत्र एतस्मिन् चुरादिगणे अस्ति। चाटयति चाटयतः, टू किल, टू इंजुर, टू ब्रेक इत्यादि अर्थे सः धातुः अस्ति चट धातु। चट धातोः निष्पन्नः शब्दः अस्ति चटका इति शब्दः। चट भेदने तस्मात् पचाद्यच्, तत्र नीच् भवति, नीच् लोपः भवति, पचादि नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति सूत्रेण अच् प्रत्यये चट च इति अस्ति, चट इति भवति। चट इत्यस्मात् पचाद्यच् नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति अच् प्रत्ययः। तर्हि किं भवति? चाट इति भवति, चट इति भवति। तस्मात् पुनः टाप्, अनन्तरम् एतत् सर्वं यथा पूर्वं। तस्मात् टाप्, तदनन्तरं चटा इति भवति, तत्र च टा इति भवति, तस्मात् कप् प्रत्ययः। तर्हि एतत् सर्वं यथा पूर्वं तत्र चटका इति शब्दः भवति। अत्रापि एवमेवं चटका इत्यस्मात् एवमेवं भवति इति एतानि उदाहरणानि तत्र दत्तानि सन्ति। क्षिपका, ध्रुवका, कन्यका, चटका इति। अत्रापि ककारात् पूर्वस्य अकारस्य इकारादेशः न भवति इति एतस्य आशयः। एतानि उदाहरणानि इदानीं समाप्तानि। तारका ज्योतिषी इति अग्रिमं वार्तिकम्। तारका ज्योतिषी इति अग्रिमं वार्तिकम्। तारकशब्दः, ज्योतिषी, ज्योतिः इत्यर्थे वर्तमान। तारकशब्दात् किं न भवति? अकारात् पूर्वस्य अकारस्य इत्थं न भवति। कस्मिन् अर्थे वर्तमान? ज्योतिषी, ज्योतिः, ज्योतिः इत्यर्थे वर्तमानात् ज्योतिः अर्थः यत्र वाच्यं भवति, ज्योतिरर्थः यत्र वाच्यः भवति, तस्मात् तारकशब्दात् इत्थं न भवति, अन्येषु अर्थेषु भवति, अन्येषु अर्थेषु भवति इति सूत्रस्य अर्थः। ज्योतिषि वाच्ये तारकेति भवति, इत्थं न भवति इति यावत्। एवं तत्र तारक इति भवति। तत्र तारक यदा तत्र ज्योतिशब्दस्य ज्योति इति, ज्योतिः इत्युक्ते नक्षत्रमित्यर्थः। अत्र नक्षत्रमित्यर्थः। ज्योतिशब्द तारकशब्दस्य अर्थद्वयमस्ति। तत्र तारक तारिका इति शब्दः अस्ति। तत्र ज्योतिः इति अर्थद्वयं, क्षम्यतां, तारका न, ज्योतिः इति अर्थद्वयं। तत्र किं किम् अस्ति? तत्र नक्षत्र इत्यपि अर्थः अस्ति, कनीनिका इत्यपि अर्थः अस्ति। कनीनिका, यदा यदा अस्माकं किं भवति, नेत्रयोः यः कृष्णवर्णस्य भागः भवति तस्य कनीनिका इति उच्यते। तदपि ज्योतिः इत्यर्थे तत्र नक्षत्रं वृषभं तारं, नक्षत्रं वृक्षं भं तारं तारकापि इति तत्र अमरकोशः तारकाक्ष्णः, तारका अक्ष्णः कनीनिका इति तत्र अमरकोशे अस्ति। तत्र दत्तमस्ति एतत् सर्वं मया उक्तं। ज्योतिः इत्यनेन नक्षत्रम् अक्ष्णः कनीनिका च विवक्षितम् अस्ति। पश्यतु, तत् भवतां पुरतः अस्ति, इदानीं भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, ज्योतिः इत्यनेन नक्षत्रमपि अस्ति, अनन्तरम् अक्ष्णः कनीनिका इति द्वयोः विवक्षा अस्ति। अत्र नक्षत्रं वृक्षं भं तारं तारकापि तारकाक्ष्णः कनीनिका इति अमरकोशः। ज्योतिषः अन्यत्र वाच्ये तारिका इति भवति, अन्येषु अर्थेषु तारिका इति प्रयोगः भवति इति आशयः। तत्र एवमस्ति,
एवं धातुः अस्ति तत्र तृधातु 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 प्लवनतरणयोः इति तृधातु तृधातोः प्लवनतरणयोः इत्यर्थे तृधातु तरति तरतः तरन्ति इति रूपमस्ति तरसि तरतः तरतः इति रूपं तस्मात् तत्र तृधातोः किं भवति अयं शब्दः निष्पन्नः भवति तृधातोः निष्पन्नः शब्दः एषः तारकशब्दः मूलतः शब्दः कं वर्ण धातुः कः अस्ति तृ इति धातुः अस्ति तृधातोः नुल् प्रत्ययः इत्युक्ते वु इति भवति नुल् प्रत्ययस्य तत्र किं भवति अक आदेशः भवति चेत् तत्र तृ योरणाकौ अक इति भवति तत्र पुनः नुल् अस्ति अचोनिति इति वृद्धि भवति चेत् तार् इति भवति वृद्धि भवति चेत् तार् इति भवति अक इति भवति तस्मात् पुनः तारक इति शब्दः तस्मात् टाप् प्रत्ययः अजाद्यत टाप् सवर्ण दीर्घः तारका इति भवति एवं रूपसिद्धिः अस्ति राइट अत्र तारका इत्यस्य अर्थः यदि नक्षत्रम् इति अस्ति अथवा कनीनिका इति अस्ति तर्हि अत्र अनेन वार्तिकेन किं क्रियते तत्र निषेधः क्रियते ककारात् पूर्वस्य अकारस्य निषेधः क्रियते तर्हि तारका इति रूपं भवति अन्येषु अन्यत्र तारिका इति भवति प्रत्ययस्तात् पूर्वस्य इदाप्यसुपः इति सूत्रेण तत्र किं भवति तारिका इति भवति तत्र दत्तमस्ति अन्यत्र तारिका इतरेषु अर्थेषु तारिका इति तत्र एवं भवति वर्णका तन्तवे इत्यस्ति वर्णका तन्तवे इति वार्तिकं वर्णका तन्तवे तत्र किमस्ति तान्तवे वर्णका इति शब्दः भवति यदा तन्तुभिः निर्मितम् इत्यर्थे तत्र पश्यतु तान्तवे गम्ये वर्णका इति भवति इत्थं न भवति इति तान्तवं नाम तन्तूनां विकारः तान्तवम् इति अस्ति तन्तूनां विकारः यदा तन्तुभिः निर्मितं यत्किमपि तादृशार्थे तन्तुभिः निर्मितं यदा स्वेट्टर् इत्यादिकं भवति खलु तन्तुभिः निर्माणं करोति तस्य वार्णकम् इति वदति तन्तूनां विकारः इत्यर्थे किं भवति तन्तु इति शब्दः अस्ति न तन्तु इति शब्दः तन्तूनां विकारः इत्यर्थे ओरञ् इति भवति खलु ओरञ् इति सूत्रेण तत्र अन्य प्रत्ययः भवति अह प्रत्ययः भवति एतत् अस्माभिः पठितम् इति मन्ये अन्य प्रत्ययः पठितं खलु यस् तर्हि किं भवति तन्तु अ इति भवति तत्र पुनः किं भवति तत्र अन्य प्रत्ययः भवति आदिवृद्धि भवति तद्धितेषु अचामातेः इति तान्तु आ तदनन्तरं किं भवति गुणः भवति गुणः अनन्तरम् अवादेशः गुणः भवति चेत् किं सर्वधातुक अर्धधातुक नै क्षम्यतां किमस्ति और गुणः तान्तो इति भवति और गुणः अनन्तरं तत्र अवादेशे तान्तव इति भवति इति शब्दः तान्तव इति शब्दः अस्ति तान्तव इति तत्र
केवलं शब्दनिष्पत्तिं दर्शितवान् अहं। वस्तुतः तत्र तान्तव इति शब्दः कथं निष्पद्यते इति तत्र दर्शितवान्। तर्हि तन्तु तत्र एवमस्ति, तन्तूनां विकारः इत्यर्थे अयं शब्दः तत्र प्रयुक्तः अस्ति, तान्तवः इति। तर्हि तस्मिन् अर्थे किं भवति, यः वर्णकशब्दः भवति तस्मात् किं न भवति इति उक्तं, तस्मात् ककारात् पूर्वस्य ककारस्य वर्णधातु। एकक्षणम् अनेकनिमेषेण एतत् समापयामि। वर्ण इति विषयः भवति अत्र। तत्र वर्ण क्रिया विस्तार गुणवचनेषु इति सूत्रम्। इति धातु। एतदस्ति, एतस्मात् धातोः अयं शब्दः निष्पन्नः। वर्ण क्रिया विस्तार गुणवचनेषु। वर्ण इति धातु। वर्ण धातोः नुल्ल तस्य अक, तर्हि वर्णक इति शब्दः भवति। वर्णक इति शब्दः भवति वर्ण धातु, तस्मात् नुल्ल प्रत्ययः युवोरनाकौ इति अक आदेशः वर्ण अक इति भवति। वर्ण अक वर्णक, एवमेव वर्णका इति भवति। तत्रापि तान्दवः इत्यर्थे अस्ति चेत् तत्र इकारादेशः न भवति, वर्णका इत्येव भवति, अन्यथा वर्णिका इति। तर्हि वर्णका इत्युक्ते किमपि तन्तुना निर्मितं छादर इत्यादिकम् आस्तरणम् इत्यादिकम् अर्थः भवति तत्र। यदि तथा अर्थः नास्ति चेत् वर्णिका इति। वर्णिका इति अस्ति। वर्णिका इत्युक्ते या स्तुतिं करोति इति वर्णिका। लोकायत सिद्धान्तस्य एक सिद्धान्तग्रन्थः अपि अस्ति वर्णिका इति। तस्य ग्रन्थस्य नाम अपि अस्ति वर्णिका इति। तत्र एवमस्ति। तावदेव। एतेन वयम् अत्र तिष्ठामः। शान्तिमन्त्रेण सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।